अन्तिमे सञ्जीवनी गोरे महोदयां श्रुत्वा वयं साक्षात् चलामः तत्र अतिथिमहोदयं सार्धं। सञ्जीवनी महोदय। आं महोदय, नमो नमः। सर्वेभ्यो नमो नमः। हरि ओम। मम नाम संजीवनी गोरे। अहं महाराष्ट्रराज्यस्य कोल्हापुरनगरे निवसामि। आरम्भे अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य कृते धन्यवादं करोमि। अहम् एकवर्षात् पूर्वं संस्कृतपठनार्थम् उत्तरप्रदेशसंस्कृतसंस्थानस्य सम्भाषणकक्षायां प्रवेशं कृतवती। प्रारम्भे अहं किमपि ज्ञातुं वक्तुं च न शक्नोमि स्म। महोदया यत् पाठयति तत् केवलं श्रुत्वा अध्ययनं करोमि स्म। किन्तु कक्षायां बहु सम्यक्तया महोदया सर्वेभ्यः बहु सम्यक्तया पाठयति बोधयति च। अतः अहम् अधुना संस्कृतभाषायां किञ्चित् सम्भाषणं कर्तुं, कथाः पठितुं, वाक्यानि रचयितुं, गीतानि गातुं च शक्नोमि। अहं संस्कृतपठनेन बहु आनन्दं प्राप्नोमि। अहं संस्कृतपठनेन बहु आनन्दं प्राप्नोमि। अतः इतः परम् अहं निश्चयेन अधिकतया संस्कृताध्ययनं कर्तुं प्रयासं करिष्यामि। उत्तरप्रदेश संस्कृतसंस्थानं संस्कृतशिक्षणस्य बहु सम्यक् समीचीनम् उत्तमं च कार्यं कुर्वन् अस्ति। एतेन माध्यमेन अस्माकं कृते लाभाः भवन्ति। अस्माकं कर्तव्यमस्ति यत् अस्माभिः संस्कृतस्य प्रसाराय कार्यं करणीयम्। सम्प्रति अहम् अधिकाधिक जनान् संस्कृतस्य अध्ययनं प्रसारं च कर्तुं वदामि। पुनः एकवारम् उत्तरप्रदेश संस्कृतसंस्थानस्य कृते बहु धन्यवादाः व्याहरामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादाः।